मिश्रा शुक्लः सर्वेषां ब्रह्मबन्धु भगिन्यां च चरणौ कोटि कोटि नमस्काराः करोमि। वर्तमानकाले अहं श्री सोमनाथ संस्कृत विश्वविद्यालये शास्त्री प्रथमवर्षे अभ्यासं करोमि। अद्य अस्माकं श्री सहस्त्र औदिच्य जालावाड़ी ब्रह्म समाजस्य सरस्वती सन्मान समारोहस्य सुन्दर कार्यक्रमे उपस्थिताः सर्वे ब्रह्मबन्धु भगिन्यः अत्र सन्ति। तेषां कृते अहं किञ्चित् संस्कृतस्य ब्राह्मणत्वस्य च महत्त्वं कथितुम् इच्छामि। यथा एका कथा अस्ति, एकः सिंहस्य शावकः पृथकः भूत्वा अजागणे सम्मिलितम् अभवत्। तथा च अजासदृशं बे बे इति रटनं कृतवान्। अनन्तरम् एकः वनस्य सिंहः तम् अदृष्टवान्। तथा च चिन्तयत्, एषः तु सिंहस्य शावकः अस्ति, तथापि अजागणे किमर्थं भ्रमति? तदनन्तरं सः वनस्य सिंहः सिंहशावकेभ्यः स्वपरिचयं दत्त्वा तस्य आत्मगौरवस्य जागृतिं च कृतवान्। तादृशी स्थितिः वर्तमानकाले अस्माकं हिन्दुजनानां ब्राह्मणजनानां च वर्तते। अस्माकम् आत्मगौरवस्य जागृति संस्कृतेन संस्कृत्याः माध्यमेन एव भविष्यति। संस्कृतं किमर्थं? सर्वप्रथमं प्रश्नमस्ति, संस्कृतं किमर्थम् आवश्यकम्? उत्तरमस्ति, अस्माकं भारतीयप्राचीनसंस्कृत्याः चतुर्वेदाः, उपनिषदः, रामायणं, महाभारतं, पुराणानि आदि सर्वे ग्रन्थाः संस्कृते एव सन्ति। तेषां पठनपाठनम् एव अस्माकं हिन्दुजनानां ब्राह्मणजनानां च कर्मः वर्तते। अतः तेषां पठनपाठनकृते संस्कृतस्य ज्ञानम् अतीव आवश्यकम्। यदा यदा वयं संस्कृतम् इति वदामः तदा तदा जनाः एवं चिन्तयन्ति यत् संस्कृतस्य तु कर्मकाण्डस्य भाषा, संस्कृते तु केवलं मन्त्राः श्लोकाः एव सन्ति, संस्कृतस्य प्रचारप्रसारम् उपयोगं केवलं ब्राह्मणजनानाम् एव कर्मः। सत्यमस्ति, संस्कृते अस्माकं कर्मकाण्डं 16 संस्काराः आदि सन्ति एव, किन्तु संस्कृतं पूर्वे अपि देवभाषा, जनभाषा आसीत्। एवं वर्तमानकालेपि जनभाषा भवितुं शक्यते एव। संस्कृतभारती इति नामकः एका संस्था अस्ति। तस्याः निवासी शिबिराः जायन्ते संस्कृतस्य। तत्र 10 दिनानि पर्यन्तं संस्कृतस्य प्रचारप्रसारम् एवम् उपयोगं कृत्वा जनेभ्यः संस्कृतस्य ज्ञानं ददन्ति। तादृशाः अनेकाः संस्थाः, कार्यक्रमाः संस्कृतस्य, हिन्दू भारतीयसंस्कृत्याः च ये उद्धारकाः मार्गदर्शकाः जनाः सन्ति ते कुर्वन्ति एव। किन्तु अस्माकं ब्राह्मणजनस्य किं कार्यं, किं कर्तव्यम् इति चिन्तयामः। यदि ब्राह्मणः कोऽपि समाजस्य मार्गदर्शनं करोति तदा एव तस्य समाजस्य दशा एवं दिशा द्वयोः परिवर्तनं जायते। अतः वयं सर्वे संस्कृतं वदामः, तथा च जनेभ्यः अपि
सम्भाषणस्य ज्ञानस्य च प्रेरणां मार्गदर्शनं च ददामः इति एव अद्य दिनस्य अस्माकं शुभसन्देशः वर्तते। अन्ते मम प्रियश्लोकः एव वदनं कृत्वा अन्तः करिष्यामि। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसं